श्रीमते रामानुजाय नमः। तपस्वाध्यायनिरतं तपस्वी वाग्विदाम्बरम् नारदं परिपप्रच्छ वाल्मीकिर्मुनिपुङ्गवम् कोऽन्वस्मिन् साम्प्रतं लोके गुणवान् कश्च वीर्यवान् धर्मज्ञश्च कृतज्ञश्च सत्यवाक्यो दृढव्रतः चारित्रेण च को युक्तः सर्वभूतेषु कोहितः विद्वान् कः कः समर्थश्च कश्चैकप्रियदर्शनः आत्मवान् को जितक्रोधः द्युतिमान् को न सूयकः कस्य बिभ्यति देवाश्च जातरोषस्य संयुगे एतदिच्छाम्यहं श्रोतुम् परं कौतूहलं हि मे महर्षे त्वं समर्थोऽसि ज्ञातुमेवं विधं नरम् श्रुत्वा चैतत्रिलोकज्ञो वाल्मीकिर्नारदो वचः श्रूयतामिति चामन्त्र्य प्रकृष्टो वाक्यमब्रवीत् बहवो दुर्लभाश्चैव ये त्वया कीर्तिता गुणाः मुने वक्ष्याम्यहं बुद्ध्वा तैर्युक्तः श्रूयतां नरः इक्ष्वाकुवंशप्रभवो रामो नाम जनैः श्रुतः नियतात्मा महावीर्यो द्युतिमान् धृतिमान् वशी बुद्धिमान् नीतिमान् वाग्मी
बुद्धिमान् नीतिमान् वाग्मी श्रीमान् शत्रुनिबर्हणः श्रीमान् शत्रुनिबर्हणः श्रीमान् शत्रुनिबर्हणः विपुलांसो महाबाहुः विपुलांसो महाबाहुः विपुलांसो महाबाहुः कम्बुग्रीवो महाहनुः कम्बुग्रीवो महाहनुः कम्बुग्रीवो महाहनुः महोरस्को महेश्वासो महोरस्को महेश्वासो महोरस्को महेश्वासो गूढजत्रुररिन्दमः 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 आजानुबाहुः सुशिराः आजानुबाहुः सुशिराः आजानुबाहुः सुशिराः सुललाटः सुविक्रमः सुललाटः सुविक्रमः सुललाटः सुविक्रमः